दिनकरवदनं तीक्ष्णदष्ट्राकरालं रं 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 रम्यतेजगिरिचलनकरं कीर्तिपञ्चादिवक्त्रम् रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं रं राक्षसान्तं सकलदिशयशं रामदूतं नमामि खं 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 खड्गहस्तं विषज्वरहरणं वेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाश खं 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 कल्पवृक्षं मणिमयमकुटं मायास्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि जलनिधिकलनं सौम्य साम्राज्यलाभं इं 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 सिद्धयोगं नतजनसदयं आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदियन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयशं रामदूतं नमामि सं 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 साक्षिरूपं विकसितवदनं पिङ्गालाक्षं सुरक्षं सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयं सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं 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 सावधानं सकलदिशयशं रामदूतं नमामि स्वरूपं स्फुटविकटमुखं सूक्ष्मावतारम् अन्तरात्मं रविशशिनननं रम्यगम्भीरभीमम् अट्टहासं सुरवरनिलयं मूर्ध्वरोमं करालम् हंसं सकलदिशयशं रामदूतं नमामि रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदष्ट्राकरालं रं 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 रम्यतेजगिरिचलनकरं कीर्तिपञ्चादिवक्त्रम् रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं रं राक्षसान्तं सकलदिशयशं रामदूतं नमामि खं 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 खड्गहस्तं विषज्वरहरणं वेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाश खं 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 कल्पवृक्षं मणिमयमकुटं मायास्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि जलनिधिकलनं सौम्य साम्राज्यलाभम् इं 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 सिद्धयोगं नतजनसदयं आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदियन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयशं रामदूतं नमामि सं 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 साक्षिरूपं विकसितवदनं
सुरक्षं सं सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करियं सं सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं सावधानं सकलदिशयशं रामदूतं नमामि। स्वरूपं स्फुटविकटमुखं सूक्ष्मावतारम् अन्तरात्मं रविशशिनननं रम्यगम्भीरभीमम् अट्टहासं सुरवरनिलयं मूर्ध्वरोमं करालम् हंसं सकलदिशयशं रामदूतं नमामि। रं रक्तवर्णं दिनकरवदनं तीक्ष्णदष्ट्राकरालं रं रम्यतेजगिरिचलनकरं कीर्तिपञ्चादिवक्त्रम् रं राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं राक्षसान्तं सकलदिशयशं रामदूतं नमामि। खं खड्गहस्तं विषज्वरहरणं वेदाङ्गदीपं खं खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाश खं कल्पवृक्षं मणिमयमकुटं मायास्वरूपं खं कालचक्रं सकलदिशयशं रामदूतं नमामि। जलनिधिकलनं सौम्य साम्राज्यलाभं इं सिद्धयोगं नतजनसदयं आर्यपूजार्चिताङ्गं इं सिंहनादम् अमृतकरतलम् आदियन्त्यप्रकाशम् इं चित्स्वरूपं सकलदिशयशं रामदूतं नमामि। सं साक्षिरूपं विकसितवदनं पिङ्गालाक्षं सुरक्षं सं सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करियं सं सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं सावधानं सकलदिशयशं रामदूतं नमामि। स्वरूपं स्फुटविकटमुखं सूक्ष्मावतारम् अन्तरात्मं रविशशिनननं रम्यगम्भीरभीमम् अट्टहासं सुरवरनिलयं मूर्ध्वरोमं करालम् हंसं सकलदिशयशं रामदूतं नमामि। रं रक्तवर्णं दिनकरवदनं तीक्ष्णदष्ट्राकरालं रं रम्यतेजगिरिचलनकरं कीर्तिपञ्चादिवक्त्रम् रं राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं राक्षसान्तं सकलदिशयशं रामदूतं नमामि। खं खड्गहस्तं विषज्वरहरणं वेदाङ्गदीपं
वेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाश खं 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 कल्पवृक्षं मणिमयमकुटं मायास्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि। जलनिधिकलनं सौम्य साम्राज्यलाभं इं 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 सिद्धयोगं नतजनसदयं आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदियन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयशं रामदूतं नमामि। सं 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 साक्षिरूपं विकसितवदनं पिङ्गालाक्षं सुरक्षं सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करियं सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं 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 सावधानं सकलदिशयशं रामदूतं नमामि। स्वरूपं स्फुटविकटमुखं सूक्ष्मावतारम् अन्तरात्मं रविशशिनननं रम्यगम्भीरभीमम् अट्टहासं सुरवरनिलयं मूर्ध्वरोमं करालम् हंसं सकलदिशयशं रामदूतं नमामि। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदष्ट्राकरालं रं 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 रम्यतेजगिरिचलनकरं कीर्तिपञ्चादिवक्त्रम् रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं रं राक्षसान्तं सकलदिशयशं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाश खं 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 कल्पवृक्षं मणिमयमकुटं मायास्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि। जलनिधिकलनं सौम्य साम्राज्यलाभम् इं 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 सिद्धयोगं नतजनसदयं आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदियन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयशं रामदूतं नमामि। सं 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 साक्षिरूपं विकसितवदनं पिङ्गालाक्षं सुरक्षं सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करियं सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं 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 सावधानं सकलदिशयशं रामदूतं नमामि।
हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारम् अन्तरात्मं रविशशिनननं रम्यगम्भीरभीमम् अट्टहासं सुरवरनिलयं मूर्ध्वरोमं करालम् हंसं सकलदिशयशं रामदूतं नमामि। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदष्ट्राकरालं रं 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 रम्यतेजगिरिचलनकरं कीर्तिपञ्चादिवक्त्रम् रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं रं राक्षसान्तं सकलदिशयशं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाश खं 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 कल्पवृक्षं मणिमयमकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि। जलनिधिकलनं सौम्यसाम्राज्यलाभम् इं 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 सिद्धयोगं नतजनसदयं आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदियन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयशं रामदूतं नमामि। सं साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करियं सं सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं सावधानं सकलदिशयशं रामदूतं नमामि। हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारम् अन्तरात्मं रविशशिनननं रम्यगम्भीरभीमम् अट्टहासं सुरवरनिलयं मूर्ध्वरोमं करालम् हंसं सकलदिशयशं रामदूतं नमामि।